सूर्यस्पर्धि किरीडमूर्ध्वतिलक प्रोल्भासि भालान्दरं कारुण्याकुलनेत्रमार्द्रहसितोल्लासं सुनासाकुडं गण्डोद्यन्मकरापकुण्डलयुगं कण्ठोज्ज्वलत्कौस्तुभं त्वद्रूपं वनमाल्य रपडलश्रीवसदि प्रं भजे केयोराङ्गद कङ्कणोत्तम महारत्नाङ्गुलीयाङ्गिद श्रीमद्बाहुचतुष्कसङ्गदगदा शृङ्घारिपङ्गेरुहा काञ्चित् काञ्चन काञ्चिलाञ्जिदलसत् पीदाम्बरालम्बिनीमालम्बे विमलाम्बुजद्वितिपदा मूर्तिं तवार्तिच्छिदम् यत्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात् कान्दं कान्तिनिधानतोऽपि मधुरं माधुर्यधुर्यादपि सौन्दर्योक्तरतोऽपि सुन्दरतरं त्वद्रूपमाश्चर्यतोऽप्याश्चर्यं भुवनेन कस्य कुदुगं पुष्णातिविष्णो विभो तत्तादृमधुरात्मकं तव वभुं सम्प्राप्य सम्बन्मयी सा देवी परमुत्सुकाचिरतरं नास्ते स्वभक्तेष्वपि तेनास्यापद न स्यापद कष्टमच्युत विभो त्वद्रूपमानोज्ञक प्रेमस्थैर्यमयादचाबलबला लक्ष्मीस्तापकरामणीयकहृदैवेयं परेष्वस्थिरेत्यस्मिन्नद्यपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपदे ये त्वध्यानगुणानुकीर्तनरसासक्ता हि भक्ता जनास्तेष्वेषा वसति स्थिरैव दैव प्रस्ता एवं भूतमनोज्ञता नवसुधानिष्यन्दसन्दोहनं त्वद्रूपं परचिद्रसायनमयं चेतोहरं शृण्वदा सद्य प्रेरयते मतिं मदयते रोमाञ्चयित्यम् त्यभि शीतबाष्पविसरैरानन्दमूर्छोद्भवै एवं भूततया हि भक्त्यभितो योगः स योगद्वयात् कर्मज्ञानमयाद् वृषोत्तमतरो योगीश्वरैर्गीयते सौन्दर्यैकरसात्मके त्वयि खलु प्रेमप्रकर्षात्मिका भक्तिर्निःश्रममेव विश्वपुरुषैर्लभ्यारमावल्लभा निष्कामं नियतस्वधर्मचरणं यत्कर्मयोगाभिधं तद्दूरेत्यफलं यदौपनिषदज्ञानोपलभ्यं पुनः तत्त्वव्यक्ततया सुदुर्गमदरं चित्तस्य तस्माद् विभो त्वत्प्रेमात्मगभक्तिरेव सततं स्वादीयसी श्रेयसी अत्यायासकराणि कर्मपटलान्याचर्य निर्मला बोधे भक्तिपथे धुचिदत्ता मायान्ति किं तावता क्लिष्ट्वा तर्कपथे परं तव वपुर्ब्रह्माख्य मन्ये पुनश्चित्तार्द्रत्वमृदे विचिन्त्य बहुभिः सिद्ध्यन्ति त्वद्भक्तिस्तु तधारसामृदञ्जरी ेन स्वयं सिद्ध्यन्ति विमलप्रबोधपदवीमक्लेशतस्तन्मदि सद्यः सिद्धिकरी जयत्यै विभो सैवास्तु मे त्वत्पदप्रेमप्रौढिरसार्द्रता द्रुततरं वादालयाधीश्वर